ॐ नमो भगवते वासुदेवाय। ध्यानश्लोकम्। सान्द्रानन्दावबोधात्मकम् अल्पमिदं कालदेशावधित्यां निर्मुक्तं नित्यमुक्तं निगमसदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्म तत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे अन्तः भाग्यं जनानाम्। नम्राणां सन्निधत्ते सततमपि पुरस्तैर्नरभ्यर्थितानपि अर्थान् कामानजस्रं वितरसि परमानन्दसान्द्राङ्गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाणी द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयम्। सूर्यस्पर्धिकिरीटमूर्धतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटं कण्ठ्योदन्मकरापकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं रुद्रूपं वनमाल्यहारपटल श्रीवत्सदीपं भजे। केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गेद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्खारिपङ्गेरुहां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवार्तिच्छिदम्। पठन्तो नामानि प्रमुदपरचिन्तौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणगदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमधते पादतुलसी परिक्राणे घ्राणं श्रवणमपि ते चारुचरिते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। दशकम् 9. ब्रह्माण्डे तपसं लोकसृष्टि स्थितः स कमलोद्भव तव हि नाभिपङ्केरुहे कुतस्विदितम् अम्बुधौ उदित मिथ्यालोकयन् तदीक्षणकुतूहलात् कुतूहलात् प्रतिदिशं विवृत्ताननग चतुर्वदनताम् अगात् विकसदस्तदृष्टम्बुजाम्। महार्णवविकूर्णिदं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कयेश कमलोदरे महदि निस्सहायो ह्यहं कुतस्विद्दिदम्बुजं समजनीति चिन्तामगात्। अमुक्षिसरोरुह किमपि कारणं सम्भवेत् इति स्मृतनिश्चयः सकल नादरुन्द्राध्वनां सुयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमधिमोहनं न तु कलेबरं दृष्टवान्। ततः सकलनाळिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्। निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमाददे भवदनुग्रहैकाग्रही। सदेन परिवत्सरे दृढसमाधिबद्धो बन्धो वसत् प्रबोधवशदे कृतः सकलु पत्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपम् अन्तर्दृश व्यजष्टपरिदुष्टधि भुजग भागाश्रयम्। किरीटमकुडोलसत्कटकहारकेयूरयुक् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलदलोलसत्कौस्तुभं वपुस्तदयी भावये कमलजन्मने दर्शितम्। श्रुतिप्रहरदसुतप्रचुरवैभव श्रीपते हरे जय जय प्रभो परमुपैषि दृष्ट्या दृशो पुरुष्वदीयमाशु मे भुवननिर्मितौ कर्मणाम् इति ध्रुवणवर्णित स्वगुणदुहिमा पाहि माम्। लभस्व भुवनत्रयी रजनदक्षधामक्षदां गृकाणमदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे। त्यूदीर्य गिरमाददा मुदितचेदसं वेधसम्। शतं कृततपास्ततः सकल दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीच्य किल कम्पितं पयसि पङ्कजं वायुनां भवद्बलविजृम्भितः पवनपादश्रीपेदवान्। तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृधे प्रजानिर्मितौ। तथाविधकृपापरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।